नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। चीना राष्ट्रे राजनाथ सिंह शी जिनपिंग मेलनम् अद्य। शांघाई उच्चस्तरमेलने पाकिस्तानाय भारतस्य प्राक् सूचना। राजनैतिकलाभाय आतङ्कतामुपयुज्य आच्छादनं करोति चेत् प्रत्याघातः भविष्यति। काले एव दहली नगर्यां हरियाणा स्वदेशी पाक गुप्तभटः न्यायबन्धने पतितः। केरळराज्ये मुख्यमन्त्रिणः उदग्रयानाय व्ययधनमिव कोटिश्च रूप्यकाणि। चिप्सन् एवियेशन् इति नाम्नि केवलं कोटिद्वयं 40 लक्षं रूप्यकाणि व्ययधनमिव सूचितमस्ति। अनुवदितं धनं ट्रेषरी नियन्त्रणे आनुकूलतां प्राकट्य। हिमाचल स्थाने मेघविस्फोटात् पृष्टो त्वरितप्रलयं समभवत्। जनद्वयस्य मृत्यु, जनत्रयाणाम् अभावः, अनेके गृहाणि निरस्तं गतानि। रक्षाकार्यक्रमः अनुवर्तितमस्ति। केरळराज्ये अतिवृष्टिः, 7 जनपदे जाग्रतानिर्देशः। वयनाड इडुक्की जनपदद्वयम् आशङ्कायां पतितमस्ति। चूरल्मला स्थाने बेली सेतुः कीलितमस्ति। वार्ताः विस्तरेण। केरळराज्ये मुख्यमन्त्रिणः उदग्रयानाय व्ययधनमिव कोटिश्च रूप्यकाणि। चिप्सन् एवियेशन् इति नाम्नि केवलं कोटिद्वयं 40 लक्षं रूप्यकाणि व्ययधनमिव सूचितमस्ति। अनुवदितं धनं ट्रेषरी नियन्त्रणे आनुकूलतां प्राकट्य भवति। सेप्टेम्बर् मासपर्यन्तम् अधुना धनम् अनुवदितमस्ति। कर्मचारिणेभ्यः वेतनवर्धनं तथा समये निवृत्तिवेतनप्रदानं च नास्ति। सर्वकारीयविद्यालयेषु भोजनप्रदानाय च आर्थिकप्रतिसन्धिः वर्तते इति कथयति सर्वकारः। किन्तु मुख्यमन्त्रिणः यात्रानिमित्तं निश्चित उदग्रयानस्य भाटकं पूर्वमेव प्रदातुं राज्यसर्वकारस्य आर्थिकप्रतिसन्धिः विघ्नं नास्ति। राज्यकोशनियन्त्रणं न्यूनीकृत्य 2.4 कोटि रूप्यकाणाम् अधिकप्रणिविम् अनुमितः सर्वकारः। 25-2000 सेप्टेम्बर् मासपर्यन्तं देयकं भाटकं प्रदातुं जून् 21 दिनाङ्के शनिवारे सर्वकारीयपरिपत्रं प्रकाशितम्। त्रयोविंशत्युत्तरद्विसहस्रे सेप्टेम्बर् 20 दिनाङ्के चिप्सन् एवियेशन् संस्थायाः उदग्रयानं 3-वर्षात्मकप्रसंविधायाः आधारे भाटकाय स्वीकरोत् सर्वकारः। आगामि सेप्टेम्बर् मासे मुख्यमन्त्रिणः उदग्रयानं भाटकाय स्वीकृत्य वर्षद्वयं पूर्तीकरोति। प्रतिमासं 25 होरापर्यन्तम् उड्डयनाय 80 लक्षं रूप्यकाणि व्ययः भवति। अधिकहोराभ्यः प्रतिहोरायै 90,000 रूप्यकाणि दातव्यानि सन्ति। सामान्यगणनायां केरला सर्वकारः चिप्सन् उदग्रयानाय 19 कोटि 20 लक्षं रूप्यकाणि व्ययीकृतानि सन्ति। VIP यात्रायै रक्तातङ्कवादिनां प्रतिरोधकार्याय च भाटकाय स्वीकृताय उदग्रयानाय एतावत् धनम् अधिव्ययं करोति चेदपि प्रयोजनं नास्ति। यदा कदापि केवलं मुख्यमन्त्री चिप्सन् उदग्रयानम् उपयोगं करोति, नो चेत् चालकुडी हाङ्गर् निस्थानके विश्रमति। सुरक्षासमस्याः उक्त्वा मुख्यमन्त्रिणः उदग्रयात्राणां विशदांशाः नियमसभायां गोपयति। वेतनवर्धनं सम्प्रार्थ्य समरं कुर्वन् आशाप्रवर्तकान् तथा निवृत्तिवेतनं समये प्राप्तं प्रतीक्षयन् प्रजान् च परिहसति सर्वकारः। प्रजानाम् अतृप्तिकाले सति स्वीय सुखजीवनाय कोटिश रूप्यकाणि व्ययीकरोति पिणरायि सर्वकारः। वार्तादलं जनम्। शांघाई उच्चस्तरमेलने पाकिस्तानोपरि वाक्प्रतिरोधं दत्त्वा प्रतिरोधमन्त्री राजनाथ सिंह पाकिस्तानः सीमाप्रान्तान् उल्लङ्घ्य राष्ट्रान्तर आतङ्कवादं केवलं परिपालयति। पाक् राष्ट्रस्य परिपोषणे वर्तित आतङ्कता प्रतिरोधनाय भारतस्य प्रत्युत्तरः भवति ऑपरेशन् सिन्दूर्। कश्चन राष्ट्राणि आतङ्कवादिजनेभ्यः केवलम् आश्रयं ददाति। एतेषाम् उपरि भारतस्य निदेशग्रहणं कठोरं भविष्यति। पहल्गाम घटना सम्बन्धी राष्ट्राणां संयुक्तप्रस्तावे परामर्शमकरोत्। इत्यतः शांघाई उच्चस्तरमेलने राष्ट्राणां संयुक्तप्रस्तावे हस्ताक्षरं न कृतवान् अस्ति गृहमन्त्री। The need to hold the perpetrators, organizers
financiers and sponsors of reprehensible acts of terrorism, including cross-border terrorism, accountable and bring them to justice. Any acts of terrorism are criminal and unjustifiable regardless of their motivation, whenever, wherever and by whomsoever committed. SCO members must condemn this evil unequivocally. Excellency, India is committed to increasing its connectivity with the Central Asia. Better connectivity not only enhances mutual trade but also fosters mutual trust. ഭാരതാംബ വിഷയെ ചിത്രനിരാസനം നിബോധയിത്വാ മുഖ്യമന്ത്രി പിണറായി വിജയः राज्यपालाय पत्रं प्रैषयत्। सार्वकारीयकार्यक्रमेषु औपचारिक औद्योगिकचिह्नं केवलं पर्याप्तं भवति। इतरप्रयोगः संविधानप्रक्रमस्य विरुद्धतां भवतीति संसूच्य आसीत् पत्रप्रेषणं। पत्राय अविलम्बम् उत्तरं प्रदास्यति राजभवन इत्यस्ति वार्तांशः। सर्वकाराय प्राप्त नियमोपदेशस्य आधारे अस्ति इदं पत्रम् इत्यस्ति विशदीकरणम्। औद्योगिककार्यक्रमेषु धर्मचिह्नाः अनुचितं स्थापयति चेत् संविधानविरुद्धं भवति इति दर्शयित्वा मुख्यमन्त्री राज्यपालाय राजेन्द्र विश्वनाथ अर्लेकर् महाशयाय पत्रम् अदात्। गतदिने प्रवृत्ते मन्त्रिसभामेलने आसीत् निर्णयं स्व्यकरोत्। घटनायां न्यायव्यवहारं कुर्यादिति CPI मन्त्रिप्रवराः अवश्यमुन्नायन्, किन्तु तत्कालं निरासनं पर्याप्तमिति निश्चिनोत्। भारताम्बा चित्रं राज्येण पालनीयं, संविधानप्रतीकं नास्तीति राज्यसर्वकारः व्यक्तयति। सर्वकारीयकार्यक्रमेषु चित्रं स्थापनीयं नास्तीति मुख्यमन्त्री राज्यपालाय प्रदत्ते पत्रे स्पष्टयति। मुख्यमन्त्रिणः पत्राय राजभवन अविलम्बं प्रत्युत्तरं प्रदास्यति। राजभवने भारतमातुः चित्रं संस्थापितविषये च राजभवन उत्तरं प्रदास्यति। राजभवने आयोजितेषु कार्यक्रमेषु राज्यपालः भारतमातुः चित्रम् उपयोगम् अकरोत्। घटनेयं कम्युनिस्ट् मन्त्रिप्रवराः विवादम् अजनयन्, किन्तु मन्त्रिप्रवराणां विवादं विगणय्य भारतमातुः चित्रं राजभवने संस्थापयत् राज्यपालः। परमस्ति विषये निरासबोधनाय राज्यसर्वकारः निश्चिनोत्। वार्तादलं जनम्। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं पादोन 5 वादने। अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।